भक्तजनों, आज हम आपको एक ऐसा शनि मंत्र सुनाने जा रहे हैं जिसका मात्र 23 बार प्रतिदिन यदि आप पाठ करें तो आपके जीवन में कभी भी शनिदेव की 7.5 दशा नहीं लगेगी एवं भगवान शनिदेव की कृपा आप पर सदैव बनी रहेगी। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम्। नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम्।